श्रीशनैश्चर्यरक्षास्तवः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमं। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्ये तां पठे नित्यं शौरिर्नां बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमं। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्ये तां पठे नित्यं शौरिर्नां बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमं। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्ये तां पठे नित्यं शौरिर्नां बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमं। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्ये तां पठे नित्यं शौरिर्नां बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमं। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्ये तां पठे नित्यं शौरिर्नां बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमं। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः
पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्येतां पठे नित्यं शौर्येर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्येतां पठे नित्यं शौर्येर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्येतां पठे नित्यं शौर्येर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्येतां पठे नित्यं शौर्येर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्येतां पठे नित्यं शौर्येर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरम्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठो निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहो राजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णं पात्वखिलं वपु रक्ष्याम्येतां पठे नित्यं शौर्येर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः।